गजाननं भूतगणादिसेवितं कपित्थजम्भोफलसारभक्षितम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। शङ्खचक्रगदापाणे द्वारकानिलयाच्युता गोविन्दा पुण्डरीकाक्ष रक्ष मां शरणागताम्। जन्माद्यस्य यतोऽन्वयादितरतश्चात्तेष्वभिज्ञस्वराट् तेने ब्रह्म हृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिकाः भुवि भावुकाः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ प्रथमोऽध्यायः। राज उवाच कथितो वंशविस्तारो भवता सोमसूर्ययोः राज्ञां च उभयवंश्यानां चरितं परमाद्भुतं यदोश्च धर्मशीलस्य नितरां मुनिसत्तमा तत्रांशेनावतीर्णस्य विष्णोर्वीर्याणि शंसनः अवतीर्य दोर्वंशे भगवान् भूतभावनः कृतवान् यानि विश्वात्मा तानि नो वद विस्तरात्। निवृत्ततर्ष्यैः उपगीयमानात् भवौषधात् श्रोत्रमनोभिरामात् क उत्तमश्लोकगुणानुवादात् पुमान् विरज्येत विना पशुघ्नात्। पितामहा मे समरे अमरञ्जयैः देवव्रतादि अतिरथैः तिमिङ्गिलैः दुरत्ययं कौरवसैन्यसागरं कृत्वा तरन् वत्सपदं स्मयत्प्लवाः। द्रौण्यस्त्रविप्लुष्टमिदं मदङ्गं सन्तानबीजं कुरु पाण्डवानां जुगोपकुक्षिं गतात्तचक्रो मातुश्च मेयः शरणं गतायाः। वीर्याणि तस्याखिलदेहभाजाम् अन्तर्बहिः पूरुषकालरूपैः प्रयच्छतो मृत्युमुतामृतं च मायामनुष्यस्य वदस्व विद्वन्। रोहिण्यासनयः प्रोक्तो रामः सङ्कर्षणस्त्वया देवक्या गर्भसम्बन्धः कुतो देहान्तरं विना कस्मात् मुकुन्दो भगवान् पितुर्गेहात् व्रजं गतः क्व वा संज्ञातिभिः सार्धं कृतवान् सात्वतां पतिः
व्रजे वसन् किमकरोत् मधुपुर्यां च केशवः भ्रातरं चावधीत् कंसं मातुरद्धा तदर्हणम् देहं मानुषमाश्रित्य कतिवर्षाणि वृष्णिभिः यदुपुर्यां सहावात्सीत् पत्न्यः कत्यभवन् प्रभोः एतदन्यच्च सर्वं मे मुने कृष्णविचेष्टितम् वक्तुमर्हसि सर्वज्ञ श्रद्धधानाय विस्तृतम् नैषाति दुःसहा क्षुन्माम् त्यक्तोदमपि बाधते पिबन्तम् त्वन्मुखाम्भोजच्युतम् हरिकथामृतम् सूत उवाच एवम् निशम्य भृगुनन्दन साधुवादम् वैयासकिः स भगवानथ विष्णुरातम् प्रत्यर्च कृष्णचरितम् कलिकल्मषघ्नम् व्याहर्तुम् आरभत भागवत प्रधानः श्रीशुक उवाच सम्यग् व्यवसिता बुद्धिः तव राजर्षि सत्तमा वासुदेव कथायां ते यज्जाता नैष्ठिकीरतिः वासुदेव कथा प्रश्नः पुरुषान् स्त्रीन् पुनातिः वक्तारं पृच्छकं श्रोतॄन् तत्पादसलिलं यथा भूमिर्दृप्तनृपौ व्याज दैत्यानीकशतायुतैः आक्रान्ता भूरि भारेण ब्रह्माणं शरणं ययौ गोर्भूत्वाश्रुमुखी खिन्ना क्रन्दन्ती करुणं विभो उपस्थितान्तिके तस्मै व्यसनं स्वमवोचत ब्रह्मा तदुपधार्याथ सह देवैस्तया सह जगाम सत्रिनयनः तीरं क्षीरपयोनिधेः तत्र गत्वा जगन्नाथं देवदेवं वृषाकपिं पुरुषं पुरुषसूक्तेन उपतस्थे समाहितः गिरं समाधौ गगने समेरितां निशम्य वेधास्त्रिदशानुवाचः गां पौरुषीं मे शृणुतामरः पुनः विधीयतामाशु तथैव माचिरम् पुरैव पुंसावधृतो धराज्वरो भवद्विरंशैर्यदुषूपजन्यताम् स यावदुर्व्याभरमीश्वरेश्वरः स्वकालशक्त्या क्षपयञ्चरेद्भुवि वसुदेव गृहे साक्षात् भगवान् पुरुषः परः जनिष्यते तत्प्रियार्थं सम्भवन्तु सुरस्त्रियः वासुदेव कलानन्तः सहस्रवदनस्वराट् अग्रतो भविता देवो हरे प्रियचिकीर्षया विष्णोर्माया भगवती यया सम्मोहितं जगत् आदिष्टा प्रभुनांशेन कार्यार्थे सम्भविष्यति श्रीशुक उवाच इत्यादिश्यामरगणान् प्रजापतिपतिर्विभुः आश्वास्य च महीं गीर्भिः स्वधाम परमं ययौ शूरसेनो यदुपतिर्मथुरामावसन् पुरीं मथुराशूरसेनाश्च विषयान् बुभुजे पुरा राजधानी ततः साभूत् सर्वयादवभूभृजाम् मथुरा भगवान् यत्र नित्यं सन्नीतो हरिः तस्यां तु कर्हिचिच्छौरिः वसुदेव कृतोद्वहः देवक्या सूर्यया सार्धं प्रयाणे रथमारुहत उग्रसेनसुतः कंसः स्वसुप्रियचिकीर्षया रश्मीन् हयानां जग्राह रौक्मैरथशतैर्वृतः 400 पारिबर्हं गजानां हेममालिनाम् आश्वानामयुतं सार्धं रथानां च 300 दासीनां सुकुमारीणां द्वेषते समलङ्कृते दुहित्रे देवकप्रादाद्याने दुहितृवत्सलः शङ्खतूर्यमृदङ्गाश्च नेदुर्दुन्दुभयः समम् प्रयाणप्रक्रमे तावद्वरवधोः सुमङ्गलम् पथि प्रग्रहिणम् कंसम् आभाष्याः शरीरवाक् अस्यास्त्वामष्टमो गर्भो हन्तायां वहसे अबुधा इत्युक्तसखलपापो भोजानां कुलपांसनः भगिनीं हन्तुमारब्धः खड्गपाणिः कचेऽग्रहीत् तं जुगुप्सितकर्माणं नृशंसं निरपत्रपम् वसुदेवो महाभाग उवाच परिसान्त्वयन् वसुदेव उवाच
श्लाघनीयगुणशूरैः भवान् भोजयशस्करः स कथं भगिनीं हन्या स्त्रियमुद्वाह पर्वणि मृत्युर्जन्मवतां वीरा देहेन सह जायते अद्य वा अब्जशतान्ते वा मृत्युर्वै प्राणिनां ध्रुवः देहे पञ्चत्वमापन्ने देही कर्मानुगो अवशः देहान्तरमनुप्राप्य प्राक्तनं त्यजते वपुः व्रजंस्तिष्ठन् पदैकेन यथैवैकेन गच्छति यथा तृणजलोकैवं देही कर्मगतिं गतः स्वप्ने यथा पश्यति देहमीदृशं मनोरथेनाभिनिविष्टचेतनः दृष्टश्रुताभ्यां मनसानुचिन्तयन् प्रपद्यते तत्किमपि ह्यपस्मृतिः यतो यतो धावति दैवचोदितं मनोविकारात्मकमापपञ्चसो गुणेषु मायारचितेषु देह्यसो प्रपद्यमानः सह तेन जायते ज्योतिर्यथैवोदकपार्थिवेष्वदः समीरवेगानुगतं विभाव्यते एवं स्वमायारचितेष्वसौ पुमान् गुणेषु रागानुगतो विमुह्यति तस्मात् न कस्यचिद्रोहं चरेत् सतताविधः आत्मनः क्षेममन्विच्छन् द्रोग्दुर्वै परतो भयम् एषा तवानुजा बाला कृपणा पुत्रिकोपमा हन्तुं नार्हसि कल्याणीम् इमां त्वं दीनवत्सलः श्रीशुक उवाच एवं ससामभिर्भेदैः बोध्यमानोऽपि दारुणः न न्यवर्तत कौरव्य पुरुषादननुव्रतः निर्बन्धं तस्य तं ज्ञात्वा विचिन्त्यानकदुन्दुभिः प्राप्तं कालं प्रतिव्योढुम् इदं तत्रान्वपद्यत मृत्युर्बुद्धिमतापोह्यो यावद्बुद्धिबलोदयम् यद्यसौ न निवर्तेत नापराधोऽस्ति देहिनः प्रदाय मृत्यवे पुत्रान् मोचये कृपणामिमां सुता मे यदि जायेरन् मृत्युर्वा न म्रियेत चेत् विपर्ययो वा किं न स्यात् गतिर्धातुर्दुरत्यया उपस्थितो निवर्तेत निवृत्तः पुनरापतेत् अग्नेर्यथा दारुवियोगयोगयोः अदृष्टतो अन्यन निमित्तमस्ति एवं हि जन्तोरपि दुर्विभाव्यः शरीरसंयोगवियोगहेतुः एवं विमृश्यतं पापं यावदात्मनिदर्शनं पूजयामास वै शौरिः बहुमानपुरःसरं प्रसन्नवदनाम्भोजो नृशंसं निरपत्रपं मनसा दूयमानेन विहसन्निदमब्रवीत् वसुदेव उवाच न हि अस्यास्ते भयं सौम्य यद्वागाः शरीरिणे पुत्रान् समर्पयिष्येस्य यतस्ते भयमुत्थितम् श्रीशुक उवाच स्वसुर्वधान्निववृते कंसस्तद्वाक्यसारवित् वसुदेवोऽपि तं प्रीतः प्रशस्य प्राविशद्गृहम् अथ काल उपावृत्ते देवकी सर्वदेवता पुत्रान् प्रसुषुवे चाष्टौ कन्यां चैवानुवत्सरम् कीर्तिमन्तं प्रथमजं कंसायानकदुन्दुभिः अर्पयामास कृच्छ्रेण सोऽनृतात् अतिविह्वलः किं दुस्सहं नु साधूनां विदुषां किमपेक्षितं किमकार्यं कदर्याणां दुस्त्यजं किं धृतात्मनां दृष्ट्वा समत्वं तच्छौरेः सत्ये चैव व्यवस्थितिं कंसस्तुष्टमना राजन् प्रहसन्निदमब्रवीत् प्रतियातु कुमारोऽयं न हि अस्मादस्ति मे भयम् अष्टमादिवयोर्गर्भान् मृत्युर्मे विहितः किल तथेति सुतमादाय ययौ आनकदुन्दुभिः नाभ्यनन्दत तद्वाक्यम् असतो विजितात्मनः नन्दाद्याये व्रजे गोप याश्चामीशां च योषितः वृष्णयो वसुदेवाद्या देवक्याद्याय दुस्त्रियः सर्वे वै देवता प्राय उभयोरपि भारत ज्ञातयो बन्धुसुहृदो ये च कंसमनोरथाः एतत् कंसाय भगवान्
शंसाभ्येत्य नारदः भूमेर्भारायमाणानां दैत्यानां च वधोद्यमम् ऋषेर्विनिर्गमे कंसो यदोन्मत्वा सुरानिति देवक्या गर्भसम्भूतं विष्णुं च स्ववधं प्रति देवकीमसुदेवं च निगृह्य निगडैर्गृहे जातमहन् पुत्रं तयोरजनशङ्कया मातरं पितरं भ्रातॄन् सर्वांश्च सुहृदस्तथा घ्नन्ति ह्यश्रुतृपोद्लुब्धा राजानप्रायशो भुवि आत्मानमिह सञ्जातं जानन् प्राग्विष्णुना हतं महासुरं कालनेमिं यदुभिः स विरुध्यता उग्रसेनं च पितरं यदुभोजान्धकाधिपं स्वयं निगृह्य बुभुजे शूरसेनान् महाबलः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ द्वितीयोऽध्यायः। श्रीशुक उवाच प्रलम्बबकचाणूरतृणावर्तमहाशनैः मुष्टिकारिष्टद्विविधपूतनाकेशिधेनुकैः अन्यैश्चासुरभूपालैर्बाणभौमादिभिर्युतः यदूनां कदनं चक्रे बलीमागधसंश्रयः ते पीडितानि विविशुः कुरु पञ्चालकेकयान् शाल्वान् विदर्भान् निषधान् विदेहान् कोसलानपि एकेतम् अनुरुन्धाना ज्ञातयः पर्युपासते हतेषु षट्सु बालेषु देवक्या उग्रसेनिना सप्तमो वैष्णवं धाम यमनन्तं प्रचक्षते गर्भो बभूव देवक्या हर्षशोकविवर्धनः भगवानपि विश्वात्मा विदित्वा कंसजं भयं यदूनां निजनाथानां योगमायां समादिशत् गच्छ देवी व्रजं भद्रे गोपगोभिरलङ्कृतम् रोहिणी वसुदेवस्य भार्यास्ते नन्दगोकुले अन्याश्च कंससंविघ्ना विवरेषु वसन्तिः देवक्या जठरे गर्भं शेषाख्यं धाम मामकं तत्सन्निकृष्य रोहिण्या उदरे सन्निवेशय अथ अहम् अंशभागेन देवक्यः पुत्रतां शुभे प्राप्स्यामि त्वं यशोदायां नन्दपत्न्यां भविष्यसि अर्चिष्यन्ति मनुष्यास्त्वां सर्वकामवरेश्वरीं धूपोपहारबलिभिः सर्वकामवरप्रदां नामधेयानि कुर्वन्ति स्थानानि च नरा भुवि दुर्गेति भद्रकालीति विजया वैष्णवीति च कुमुदा चण्डिका कृष्णा माधवी कन्यकेति च माया नारायणीशानि शारदेत्यम्बिकेति च गर्भसङ्कर्षणात्तं वै प्राहुः सङ्कर्षणं भुवि रामेति लोकरमणात् बलं बलवदश्रयात् सन्दिष्टैवं भगवता तथेत्योमिति तद्वचः प्रतिगृह्य परिक्रम्य गां गता तत्तथा करोत् गर्भे प्रणीते देवक्या रोहिणीं योगनिद्रया अहो विस्रंसितो गर्भ इति पौरा विचुक्रुषुः भगवानपि विश्वात्मा भक्तानामभयङ्करः आविवेशांशभागेन मन आनकदुन्दुभेः स बिभ्रत्पौरुषं धामा भ्राजमानो यथा रविः दुरासदोति दुर्धर्षो भूतानां सम्बभूवः ततो जगन्मङ्गलमच्युतांशं समाहितं शूरसुतेन देवी दधार सर्वात्मकमात्मभूतं काष्ठा यथानन्दकरं मनस्तः सा देवकी सर्वजगन्निवासभूता नितरां नरेजे भोजेन्द्रगेहेऽग्निशिखे वरुद्धा सरस्वती ज्ञानखले यथा सती तां वीक्ष्य कंसः प्रभयाजितान्तरां विरोचयन्तीं भवनं शुचिस्मिताम् आहैष मे प्राणहरो हरिर्गुहां ध्रुवं श्रितो यन्न पुरेयमीदृशी किमद्य तस्मिन् करणीयमाशु मे यदर्थतन्त्रो न विहन्ति विक्रमम् स्त्रिया स्वसुर्गुरुमत्यावधोऽयं यशश्रियं हन्त्यनुकालमायुः
स एष जीवन् खलु सम्परेतो वर्तेत योऽत्यन्तनुशंसितेन देहे मृते तम् मनुजाः शपन्ति गन्ता तमोन्धम् तनुमानिनो ध्रुवम् इति घोरतमाद्भावात् सन्निवृत्तः स्वयं प्रभुः आस्ते प्रतीक्षन् तज्जन्म हरेर्वैरानुबन्धकृत आसीनः संविशंस्तिष्ठन् भुञ्जानः पर्यटन्महीं चिन्तयानो ऋषिकेशम् अपश्यत् तन्मयम् जगत् ब्रह्मा भवश्च तत्रैत्य मुनिभिर्नारदादिभिः देवैः सानुचरैः साकम् गीर्भिर्वृषणमैडयन् सत्यव्रतम् सत्यपरम् त्रिसत्यम् सत्यस्य योनिम् निहितम् च सत्ये सत्यस्य सत्यमृतसत्यनेत्रम् सत्यात्मकम् त्वाम् शरणम् प्रपन्नाः एकायनोऽसौ द्विफलस्त्रिमूलः चतुरसः पञ्चविधः षडात्मा सप्तत्वग अष्टविटपो नवाक्षो दशच्छदी द्विखगो हि आदिवृक्षः त्वमेक एवास्य सतप्रसूतिः त्वम् सन्निधानम् त्वमनुग्रहश्च त्वन्मायया संवृतचेतसत्त्वाम् पश्यन्ति नानानविपश्चितो ये बिभर्षि रूपाण्यमबोध आत्मा क्षेमाय लोकस्य चराचरस्य सत्त्वोपपन्नानि सुखावहानि सतामभद्राणि मुहुः कलानाम् त्वय्यम्बुजाक्षाखिलसत्त्वधाम्नि समाधिनावेशितचेतसैके त्वत्पादपोतेन महत्कृतेन कुर्वन्ति गोवत्सपदम् भवाब्धिम् स्वयं समुत्तीर्य सुदुस्तरम् द्युमन् भवार्णवम् भीममदभ्रसौहृदाः भवत्पदाम्भोरुहनावमत्र ते निधाय याता सदनुग्रहो भवान् येऽन्येऽरविन्दाक्ष विमुक्तमानिनः त्वय्यस्तभावात विशुद्धबुद्धयः आरुह्य कृत्स्वेन परम् पदम् ततः पतन्त्यधोनादृतयुष्मदङ्घ्रयः तथा न ते माधव तावकाः क्वचित् भ्रश्यन्ति मार्गात् त्वयि बद्धसौहृदाः त्वयाभिगुप्ता विचरन्ति निर्भया विनायकानीकपमूर्धसु प्रभो सत्त्वम् विशुद्धम् श्रयते भवान् स्थितौ शरीरिणाम् श्रेय उपायनम् वपुः वेदक्रियायोगतपः समाधिभिः तवार्हणम् येन जनः समीहते सत्त्वम् न चेद्धातरिदम् निजम् भवेत् विज्ञानमज्ञानभिदापमार्जनम् गुणप्रकाशैरनुमीयते भवान् प्रकाशते यस्य च येन वा गुणः न नामरूपे गुणजन्म कर्मभिः निरूपितव्ये तव तस्य साक्षिणः मनोवचोभ्यामनुमेयवर्त्मनो देवक्रियायाम् प्रतियन्त्यथापिः शृण्वन् गृणन् संस्मरयंश्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते क्रियासु यस्त्वच्चरणारविन्दयोः आविष्टचेता न भवाय कल्पते दिष्ट्या हरेस्या भवतः पदो भुवो भारोपनीतस्तव जन्मनेशितुः दिष्ट्याङ्किताम् त्वत्पदकैः सुशोभनैः द्रक्ष्यामगाम् द्याम् च तवानुकम्पिताम् न ते भवस्येष भवस्य कारणम् विना विनोदम् बत तर्कयामहे भवो निरोधस्थितिरप्यविद्यया कृता यतस्त्वय्यभयाश्रयात्मने मत्स्याश्वकच्छपनृसिंहवराहंसराजन्य विबुधेषु कृतावतारः त्वम् पासिनस्त्रिभुवनम् च यथाधुनेश भारम् भुवो हरयदुत्तमवन्दनम् ते दिष्ट्याम्बते कुक्षिगतः परः पुमान् अंशेन साक्षात् भगवान् भवायनः मा भूद्भयम् भोजपतेर्मुमूर्षोः गोप्ता यदूनाम् भविता तवात्मजः श्रीशुक उवाच
इत्यभिष्टूय पुरुषं यद्रूपमनिदं यथा ब्रह्मेशानौ पुरोधाय देवाः प्रतिययुर्दिवम्। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवतमहापुराणम् दशमस्कन्धः अथ तृतीयोऽध्यायः। श्रीशुक उवाच अथ सर्वगुणोपेतः कालः परमशोभनः यर्ह्येवाजनजन्मर्क्षम् शान्तर्क्षग्रतारकम् दिशः प्रसेदुर्गगनम् निर्मल उडुगणोदयम् महीमङ्गलभूयिष्ठपुरग्रामव्रजाकरा नद्य प्रसन्न सलिला ह्रदा जलरुहश्रियः द्विजालिकुलसन्नादस्तवकावनराजयः ववौ वायुः सुखस्पर्शः पुण्यगन्धवः शुचिः अग्नयश्च द्विजातीनां शान्तास्तत्र समिन्धता मनांस्यासन् प्रसन्नानि साधूनामसुरद्रुहाम् जायमाने जने तस्मिन्नेदुर्दुन्दुभयो दिवि जगुः किन्नरगन्धर्वाः तुष्टुवुः सिद्धचारणाः विद्याधर्यश्च नृतुः अप्सरोभिः समम् तदा मुमुचुर्मुनयो देवाः सुमनांसि मुदान्विताः मन्दम् मन्दम् जलधर जगर्जुरनुसागरम् निशीथे तम उद्भूते जायमाने जनार्दने देवक्याम् देवरूपिण्याम् विष्णुः सर्वगुहाशयः आविरासीत् यथा प्राच्याम् दिशीन्दुरिव पुष्कलः तमद्भुतम् बालकमम्बुजक्षणम् चतुर्भुजम् शङ्खगदायुधायुधम् श्रीवत्सलक्ष्मम् गलशोभिकौस्तुभम् पीताम्बरम् सान्द्रपयोदसौभगम् महार्हवैदूर्यकिरीटकुण्डलत्विषा परिष्वक्त सहस्रकुन्तलम् उद्दामकाञ्चङ्गदकङ्कणादिभिः विरोचमानम् वसुदेवैक्षता तमद्भुतम् बालकमम्बुजक्षणम् चतुर्भुजम् शङ्खगदायुधायुधम् श्रीवत्सलक्ष्मम् गलशोभिकौस्तुभम् पीताम्बरम् सान्द्रपयोदसौभगम् महार्हवैडूर्यकिरीटकुण्डलत्विषा परिष्वक्तसहस्रकुन्तलम् उद्दामकाञ्चङ्गदकङ्कणादिभिः विरोचमानम् वसुदेव ऐक्षता सविस्मयोत्फुल्लविलोचनो हरिम् सुतम् विलोक्यानकदुन्दुभिस्तदा कृष्णावतारोत्सवसम्भ्रमो स्पृशन् मुदा द्विजेभ्यो युतमाप्लुतो गवाम् अथैनमस्तौ अवधार्य पूरुषम् परम् नताङ्गः कृतधीकृताञ्जलिः स्वरोचिषा भारतसूतिगाग्रहम् विरोचयन्तम् गतभिः प्रभाववित् वसुदेव उवाच विदितोऽसि भवान् साक्षात् पुरुषप्रकृतेः परः केवलानुभवानन्दस्वरूपः सर्वबुद्धिदृक् स एव स्वप्रकृत्येदम् सृष्ट्वाग्रे त्रिगुणात्मकम् तदनुम् त्वम् हि अप्रविष्टः प्रविष्टैव भाव्यसे यथ मे विकृता भावाः तथा ते विकृतैः सह नानावीर्याः पृथग्भूत विराजम् जनयन्ति हि सन्निपत्य समुत्पाद्य दृश्यन्तेऽनुगता इव प्रागेव विद्यमानत्वान् न तेषामिह सम्भवः एवम् भवान् बुद्ध्यनुमेयलक्षणैः गाह्यै गुणैः सन्नपि तद्गुणाग्रहः अनावृतत्वात् बहिरन्तरम् न ते सर्वस्य सर्वात्मनात्मवस्तुनः ययात्मनो दृश्य गुणेषु सन्निति व्यवस्यते स्वव्यतिरेकतो बुधः विनानुवादम् न च तन्मनीषितम् सम्यग्यतस्त्यक्तमुपाददत् पुमान् त्वत्तोऽस्य जन्म स्थिति संयमान् विभो वदन्त्यनीहादगुणादविक्रियात् त्वयीश्वरे ब्रह्मणि नो विरुध्यते त्वदाश्रयत्वादुपचर्यते गुणैः सत्त्वम् त्रिलोकस्थितये स्वमायया बिभर्षि शुक्लम् खलु वर्णमात्मनः
सर्गाय रक्तं रजसोपबृंहितं कृष्णं च वर्णं तमसा जनात्यये त्वमस्य लोकस्य विभोरिरक्षिषुः गृहेऽवतीर्णोऽसि ममाखिलेश्वर राजन्यसंज्ञासुरकोटियूथपैः निर्व्यूह्यमानानि हनिष्यसे च मुः अयं त्वसभ्यस्तव जन्मनौ गृहे श्रुत्वाग्रजांस्ते न्यवधीत् सुरेश्वर सतेऽवतारं पुरुषैः समर्पितं श्रुत्वाधुनैवाभिसरत्युदायुधः श्रीशुक उवाच अथैनमात्मजं वीक्ष्य महापुरुषलक्षणं देवकी तमुपाधावत् कंसाद्भीता शुचिस्मिता देवक्युवाच रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारं सत्तामात्रं निर्विशेषं निरीहं सत्त्वं साक्षात् विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वाधिभूतं गतेषु व्यक्ते अव्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वं निमेषादिर्वत्सरां तो महीयान् तं त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत त्वत्पादाब्जं प्राप्य यदृच्छयाद्य स्वस्थश्येते मृत्युरस्मादपैति सत्त्वं घोरादुग्रसेनात्मजान्नः त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां सुशिष्टाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवधेतोः कंसादहमधीरधीः उपसंहर विश्वात्मन् अदोद्रूपमलौकिकं शङ्खचक्रगदा पद्मश्रियाजुष्टं चतुर्भुजम् उपसंहर विश्वात्मन् अदोरूपमलौकिकं शङ्खचक्रगदा पद्मश्रियाजुष्टं चतुर्भुजम् विश्वं यदेतत् स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगो भूत अहो नृलोकस्य विडम्बनं हि तत् श्रीभगवानुवाच त्वमेव पूर्वसर्गे भूः पृश्निः स्वायम्भुवे सति तदायं सुतपा नाम प्रजापतिरकल्मषः युवां मयि ब्रह्मणादिष्टौ प्रजासर्गे यदा ततः सन्नियम्येन्द्रियग्रामं ते पाथे परमं तपः वर्षवातातपहिमा घर्मकालगुणाननो सहमानौ श्वासरोधविनिर्धूतमनोमलौ शीर्णपर्णानिलाहारौ उपशान्तेन चेतसा मत्तः कामानभीप्सन्तौ मदाराधनमीहतुः एवं वां तप्यतोस्तीव्रं तपः परमदुष्करं दिव्यवर्षसहस्राणि द्वादशेयुर्मदात्मनोः तदा त्वां परितुष्टोऽहम् अमुना वपुषा नघे तपसा श्रद्धया नित्यं भक्त्या न हृदि भावितः प्रादुरासं वरदराट् युवयो कामदित्सया प्रियतां वर इत्युक्ते मादृशो वामृतः सुतः अजुष्टग्राम्य विषयौ अनपत्यौ च दम्पती नवव्राथे अपवर्गं मे मोहितौ मम मायया गते मयि युवां लब्ध्वा वरं मत्सदृशं सुतं ग्राम्यान् भोगान् भुञ्जातां युवां प्राप्तमनोरथौ अदृष्ट्वान्यतमं लोके शीलौदार्यगुणैः समम् अहं सुतो वामभवं पृश्निगर्भ इति श्रुतः तयोर्वा पुनरेवाहम् आदित्याम् आसकश्यपात् उपेन्द्र इति विख्यातो वामनत्वाच्च वामनः तृतीयेऽस्मिन् भवेऽहं वै तेनैव वपुषाथवाम् जातो भूयस्तयोरेव सत्यं ये व्याहृतं सति एतद्वादर्शितं रूपं
प्राग्जन्मस्मरणाय मे नान्यथा मद्भवं ज्ञानं मर्त्यलिङ्गेन जायते युवां मां पुत्रभावेन ब्रह्मभावेन च सकृत् चिन्तयन्तौ कृतस्नेहौ यास्येथे मद्गतिं पराम् श्रीशुक उवाच इत्युक्त्वासीधरिस्तूष्णीं भगवानात्ममायया पित्रो सम्पश्यतो सद्यो बभूव प्राकृतः शिशुः ततश्च शौरिर्भगवत्प्रचोदितः सुतं समादाय ससूतिका गृहात् यदा बहिर्गन्तुमियेष तर्ह्यजा या योगमाया जनिनन्दजायया तया हृतप्रत्यय सर्ववृत्तिषु द्वास्थेषु पौरेष्वपि शायितेष्वथ द्वारस्तु सर्वापीता दुरत्यया बृहत्कपाटाय सकीलशृङ्खलैः ता कृष्णवाहे वसुदेवागते स्वयं व्यवर्यं तथा तमोरवेः ववर्षपर्जन्योपांशुगर्जितः शेषोन्मगात् वारिनिवारयन् फणैः मघो निवर्ष्यच्च सकृद्यमानुजा गम्भीरतो यौघजवोर्मिफेनिला भयानका वर्तशताकुला नदी मार्गं ददौ सिन्धुरिव श्रियः पतेः नन्दव्रजं शौरिरुपेत्य तत्र तान् गोपान् प्रसुप्तानुपलभ्य निद्रया सुतं यशोदाशयने निधाय तत् सुतामुपादाय पुनर्गृहानगात् देवक्याशयनेन्यस्या वसुदेवोऽथ दारिकाम् प्रतिमुच्य पदोर्लोहम् आस्ते पूर्ववदावृतः यशोदानन्दपत्नी च जातम् परमबुध्यता न तल्लिङ्गपरिश्रान्ता निद्रयापगतस्मृतिः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणम् दशमस्कन्धः अथ चतुर्थोऽध्यायः। श्रीशुक उवाच बहिरन्तः पुरद्वारः सर्वाः पूर्ववदावृताः ततो बालध्वनिं श्रुत्वा गृहपालाः समुत्थिताः ते तु तूर्णमुपव्रज्य देवक्या गर्भजन्म तत् आचख्युर्भोजराजाय यदुद्विग्नः प्रतीक्षते सतल्पात्तूर्णमुत्थाय कालोऽयमिति विह्वलः सूतिगृहम् अगात्तूर्णम् प्रस्खलन्मुक्तमूर्धजः तमाह भ्रातरं देवी कृपणा करुणं सति स्नुषेयं तव कल्याण स्त्रियं माहन्तुमर्हसि बहवो हिंसिता भ्रातः शिशवः पावकोपमाः त्वया दैवनिसृष्टेन पुत्रिकैका प्रदीयताम् नन्वहं ते हि अवरजा दीना हतसुता प्रभो दातुमर्हसि मन्दाय अङ्गे मां चरमां प्रजाम्। श्रीशुक उवाच उपगृह्यात्मजाम् एवं रुदत्यादीनदीनवत् याचितस्तामि निर्भर्त्स्य हस्तात् आचिच्छिदे खलः तां गृहीत्वा चरणयोः जातमात्रां स्वसुसुताम् अपोथयत्शिलापृष्ठे स्वार्थोन्मूलितसौहृदः सा तद्हस्तात् समुत्पत्य सद्यो देव्यम्बरं गता अदृश्यतानुजा विष्णोः सायुधाष्टमहाभुजा दिव्यस्रगम्बरा लेपरत्नाभरणभूषिता धनुशूलेषु चर्मासि शङ्खचक्रगदाधरा सिद्धचारणगन्धर्वैः अप्सरः किन्नरोरगैः उपाहृतोरुबलिभिः स्तूयमानोदमब्रवीत् किं मया हतया मन्दा जातः खलु तवान्तकृत यत्र क्व वा पूर्वशत्रुर्माहिंसि कृपणान्वृथा इति प्रभाष्यतं देवी माया भगवती भुवि बहुनामनिकेतेषु बहुनामा बभूवः तया भीतमाकर्ण्य कंसः परमविस्मितः देवकीमसुदेवं च विमुच्य प्रश्नितोऽब्रवीत् अहो भगिनि अहो भामा मया वाम्बत पाप्मना पुरुषादैवापत्यं बहवो हिंसिता सुताः सत्त्वहं त्यक्तकारुण्यः त्यक्तज्ञातिसुहृत्खलः कान् लोकान् वै गमिष्यामि ब्रह्महेव मृतस्वसन्
दैवमप्यनृतं वक्ति न मर्त्या एव केवलम् यद्विश्राम्भादहं पापः स्वसुर्निहतवान् शिशोन् मा शोचतं महाभागौ आत्मजान् स्वकृतं भुजः जन्तवो न सदैकत्र दैवाधीनास्तदा सते भुवि भौमानि भूतानि यथा नान्त्यपयान्ति च नायमात्मा तथैतेषु विपर्येति यथैव भूः यथा नेवं विदो भेदो यथा आत्मविपर्ययः देहयोगवियोगौ च संसृतिर्न निवर्तते तस्माद् भद्रे स्वतनयान् मया व्यापादितानपि मा अनुशोचयतः सर्वः स्वकृतं विन्दते वशः यावद्धतोऽस्मि हन्तास्मीति आत्मानं मन्यते स्वदृक् तावत्तदभिमान्यज्ञो बाध्यबाधकतां यात् क्षमध्वं मम दौरात्म्यं साधवो दीनवत्सलाः इत्युक्त्वाश्रुमुखपादौ शालस्वस्रोरथाग्रहीत मोचयामास निगडात् विश्रब्धः कन्यका गिरा देवकीमसुदेवं च दर्शयन्नात्मसौहृदं भ्रातुः समनुतप्तस्य क्षान्त्वा रोषं च देवकी व्यसृजद्वसुदेवश्च प्रहस्यतामुवाचः एवमेतत् महाभागा यथा वदसि देहिनाम् अज्ञानप्रभवान्हं धीः स्वपरेतिभिधायतः शोकहर्षभयद्वेषलोभमोहमदान्विताः मिथोघ्नन्तं न पश्यन्ति भावैर्भावं पृथुग्दृशः श्रीशुक उवाच कंस एवं प्रसन्नाभ्यां विशुद्धं प्रतिभाषितः देवकी वसुदेवाभ्याम् अनुज्ञातो विशद्गृहम् तस्यां रात्र्यां व्यतीतायां कंस आहूय मन्त्रिणः तेभ्य आचष्ट तत्सर्वं यदुक्तं योगमायया आकर्ण्य भर्तृर्गदितं तमोचुर्देवशत्रवः देवान् प्रतिकृतामर्षा दैतेयानातिकोविदाः एवं चेत्तर्हि भोजेन्द्र पुरग्रामं व्रजादिशो अनिर्दशान्निर्दशांश्च हनिष्यामोऽद्य वै शिशोन् किमुद्यमै करिष्यन्ति देवाः समरभीरवः नित्यमुद्विग्नमनसो जाघोषैर्धनुषस्तव अस्य तस्ते शरौरातैः हन्यमानाः समन्ततः जिजीविषवसुत्सृज्य पलायनपराययुः केचित् प्राञ्जलयो दीना न्यस्तशस्त्रादिवौकसः मुक्तकच्छशिखा केचित् भीता स्मैतिवादिनः न त्वं विस्मृत शस्त्रास्त्रान् विरथान् भयसंवृतान् हंस्यन्यासक्तिविमुखान् भग्नचापानयुध्यतः किं क्षेमशूरैर्विबुधैः असंयुगविकथनैः रहोजुषा किं हरिणा शम्भुना वावनौकसा किमिन्द्रेणाल्पवीर्येण ब्रह्मणा वा तपस्यता तथापि देवा सापत्न्यान् नोपेक्षा इति मन्महे ततस्त्वन्मूलखनने नियुङ्क्ष्वास्मात् अनुरतान् यथा मयोऽङ्गे समुपेक्षितो नृभिः न शक्यते रूढपदश्चिकित्सितुम् यथेन्द्रियग्रामोपेक्षितस्तथा रिपुर्महान् बद्धबलो न चाल्यते मूलं हि विष्णुर्देवानां यत्र धर्मः सनातनः तस्य च ब्रह्म गोविप्राः तपो यज्ञाः सदक्षिणाः तस्मात् सर्वात्मना राजन् ब्राह्मणान् ब्रह्मवादिनः तपस्विनो यज्ञशीलान् गाश्च हन्मोहविर्दुगाः विप्रागावश्च वेदाश्च तपः सत्यं दमः शमः श्रद्धा दया तितिक्षा च क्रतवश्च हरेस्तनूः स हि सर्वसुराध्यक्षो ह्यसुरद्विड्गुहाशयः तन्मूला देवताः सर्वाः सेश्वराः स चतुर्मुखाः अयं वै तद्वधोपायो यदृशीणां विहिंसनम् श्रीशुक उवाच एवं दुर्मन्त्रिभिः कंसा सह सम्मन्त्र्य दुर्मतिः ब्रह्महिंसां हितं मेने कालपाशावृतोऽसुरः सन्दिश्य साधुलोकस्य कदने कदनप्रियान् कामरूपधरान् दिक्षु दानवान् गृहमाविशत तं वै रजप्रकृतस्य तमसा मूढचेतसः
सतां विद्वेषमाचेरुः आरादागतमृत्यवः आयुश्रियं यशो धर्मं लोकानाशिषयेव च हन्ति श्रेयांसि सर्वाणि पुंसो महदतिक्रमः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवतमहापुराणम् अथ पञ्चमोऽध्यायः। श्रीशुक उवाच नन्दस्त्वात्मज उत्पन्ने जाताह्लादो महामनाः आहूय विप्रान् वेदज्ञान् स्नातः शुचिरलङ्कृतः वाचयित्वा स्वस्त्ययनं जातकर्मात्मजस्य वै कारयामास विधिवत् पितृदेवार्चनं तथा धेनूनां नियुते प्रादात् विप्रेभ्यः समलङ्कृते तिलाद्रीन् सप्तरत्नौघशातकौम्भाम्बरावृतान् कालेन स्नानशौचाभ्यां संस्कारैस्तपसेज्जया शुध्यन्ति दानैः सन्तुष्ट्या द्रव्याण्यात्मात्मविद्यया सौमङ्गल्यगिरो विप्राः सूतमागधवन्दिनः गायकाश्च जगुर्नेदुर्भेर्यो दुन्दुभयो मुहुः व्रजः संसृष्टसंसिक्तद्वाराजिरगृहान्तरः चित्रध्वजपताकास्त्रचैलपल्लवतोरणैः गावो वृषावत्सतरा हरिद्रातैलरूषिताः विचित्रधातुर्बर्हस्रग्वस्त्रकाञ्चनमालिनः महार्हवस्त्राभरणकञ्चुकोष्णीशभूषिताः गोपा समाययोराजन्नानोपायनपाणयः गोप्यश्चाकर्ण्यमुदिता यशोदाय सुतोद्भवम् आत्मानं भूषयाञ्चक्रुः वस्त्राकल्पाञ्जनादिभिः नवकुङ्कुमकिञ्जल्कमुखपङ्कजभूतयः बलिभिस्त्वरितं जग्मुः पृथुश्रोण्यश्चलत्कुचाः गोप्यः सुमृष्टमणिकुण्डलनिष्ककण्ठ्याः चित्राम्बरापथिशिखाच्युतमाल्यवर्षाः नन्दालयं सवलया व्रजतिर्विरेजुः व्यालोलकुण्डलपयोधरहारशोभाः ता आशिषप्रयुञ्जानाश्चिरं पायीति बालके हरिद्राचूर्णतैलाद्भिः सिञ्चन्त्योजनमुज्जगुः अवाद्यन्तविचित्राणि वादित्राणि महोत्सवे कृष्णे विश्वेश्वरे अनन्ते नन्दस्य व्रजमागते गोपाः परस्परं हृष्टा दधिक्षीरघृताम्बुभिः आसिञ्चन्तो विलिम्पन्तो नवनीतैश्च चिक्षिपुः नन्दो महामनास्तेभ्यो वासोऽलङ्कारगोधनम् सूतमागधवन्दिभ्यो येऽन्ये विद्योपजीविनः तैस्तैकामैरदीनात्मा यथोचितमपूजयत् विष्णोराराधनार्थाय स्वपुत्रस्योदयाय च रोहिणी च महाभागा नन्दगोपाभिनन्दिता व्यचरद्दिव्यवासस्रकण्ठाभरणभूषिता ततारभ्य नन्दस्य व्रजः सर्वसमृद्धिमान् हरेर्निर्वासात्मगुणैः रमाक्रीडमभूनृपा गोपान् गोकुलरक्षायां निरूप्य मथुरां गतः नन्दः कंसस्य वार्षिक्यं करं दातुं कुरुद्वः वसुदेव उपश्रुत्य भ्रातरं नन्दमागतं ज्ञात्वा दत्तकरं राज्ञे ययौ तदवमोचनं तं दृष्ट्वा सहसोत्थाय देहप्राणम् इवागतम् प्रियतमं दोर्भ्यां सस्वजे प्रेम विह्वलः पूजितः सुखमासीनः पृष्ट्वा नामयमादृतः प्रसक्तधी स्वात्मजयोरिदमाह विशाम्पते दिष्ट्या भ्रातप्रवयसा इदानीमप्रजस्यते प्रजाशाय निवृत्तस्य प्रजा यत्समपद्यत दिष्ट्या संसारचक्रेऽस्मिन् वर्तमानः पुनर्भवः उपलब्धो भवानद्य दुर्लभं प्रियदर्शनं नैकत्र प्रियसंवासः सुहृदां चित्रकर्मणाम् ओघेन व्यूह्यमानानां प्लवानां स्रोतसो यथा कच्चित् पशव्यं निरुजं भूर्यं वोतृणवीरुधं बृहद्वनं तदधुना यात्रा सेत्वं सुहृद्वृतः भ्रातर्मम सुतः कच्चित् मात्रा सह भवद्व्रजे
तातं भवन्तं मन्वानो भवद्भ्यामुपलालितः पुंसस्त्रिवर्गो विहितः सुहृदो ह्यनुभावितः न तेषु क्लिश्यमानेषु त्रिवर्गोऽर्थाय कल्पते। नन्द उवाच अहो ते देवकी पुत्राः कंसेन बहवो हताः एकावशिष्टा वरजा कन्या सापि दिवं गता नूनं हि अदृष्टनिष्ठोऽयम् अदृष्टपरमो जनः अदृष्टमात्मनस्तत्त्वं यो वेद न समुह्यति। वसुदेव उवाच करो वैवार्षिको दत्तो राज्ञे दृष्टा वयं च वः नेहस्थेयं बहुतिथं सन्ति उत्पाताश्च गोकुले। श्रीशुक उवाच इति नन्दादयो गोपाः प्रोक्तास्ते शौरिणा ययुः अनोभिरनडुत्युक्तैः तमनुज्ञाप्य गोकुलम्। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवतमहापुराणम् अथ षष्ठोऽध्यायः। श्रीशुक उवाच नन्दः पतिवचः शौरेः नमृषेति विचिन्तयन् हरिं जगाम शरणम् उत्पातागमशङ्कितः कंसेन प्रहिता घोरा पूतना बालघातिनी शिशूञ्च चारनिघ्नन्ति पुरग्रामव्रजादिषु न यत्र श्रवणादीनि रक्षोघ्नानि स्वकर्मसो कुर्वन्ति सात्वतां भर्तुः यातु धान्यश्च तत्र हि साखेचर्येकदोपेत्या पूतनानन्दगोकुलम् योषित्वा माययात्मानं प्राविशत् कामचारिणी तां केशबन्धव्यतिशक्तमल्लिकां बृहन्नितम्बस्तनकृच्छ्रमध्यमां सुवाससंकम्पितकर्णभूषणत्विषोल्लसत् कुन्तलमण्डिताननां वल्गुस्मितापाङ्गविसर्गवीक्षितैः मनोहरन्ती मनिताम्रजौकसाम् अमंसतां भोजकरेण रूपिणीं गोप्यश्रियं द्रष्टुमिवागतां पतिम् बालग्रहस्तत्र विचिन्वती शिशुन् यदृच्छयानन्दगृहे सदन्तकम् बालं प्रतिच्छन्न निजोरुतेजसं ददर्श तल्पेऽग्निमिवाहितं भसि विबुध्यतां बालकमारिकाग्रहं चराचरात्मा स निमीलिते क्षणः अनन्तमारोपयदङ्कमन्तकं यथोरगं सुप्तमबुद्धिरज्जुधीः तां तीक्ष्णचित्तामतिवामचेष्टितां वीक्ष्यान्तराकोशपरिच्छदासिवत् वरस्त्रियं तत्प्रभया च धर्षिते निरीक्षमाणे जननीह तिष्ठताम् तस्मिन् सनं दुर्जरवीर्यमुल्बणं घोराङ्कमादाय शिशोर्ददावथ गाढं कराभ्यां भगवान् प्रपीड्य तत् प्राणैः समं रोषसमन्वितोऽपि बत सा मुञ्च मुञ्चालमिति प्रभाषिणी निष्पीड्यमानाखिलजीवमर्मणि विवृत्य नेत्रे चरणौ भुजौ मुहुः प्रस्विन्नगात्राक्षिपतिरुरोदः तस्या स्वनेनातिगभीररंहसा साद्रिर्महीदौश्च जचालसग्रह रसादिशश्च प्रतिनेदिरे जनाः पेतुक्षितौ वज्रनिपातशङ्कया निशाचरीत्थं व्यथितस्तनाव्यसुः व्यादाय केशांश्चरणौ भुजौ अपि प्रसार्य गोष्ठे निजरूपमस्थिता वज्राहतो वृत्र इवापतन् नृपा पतमानोऽपि तद्देहः त्रिगव्युत्यन्तरद्रुमान् चूर्णयामास राजेन्द्र महदासीत् तदद्भुतम् ईशामात्रोग्रदंष्ट्रास्यम् गिरिकन्दरनासिकम् गण्डशैलस्तनं रौद्रं प्रकीर्णारुणमूर्धजम् अन्धकूपगभीराक्षं पुलिनारोह भीषणम् बद्धसेतुभुजोर्वङ्घ्रि शून्यतोयह्रदोदरम् सन्तत्र सुस्मतद्वीक्षा गोपा गोप्यः कलेवरम् पूर्वं तु तन्निस्वनितभिन्नहृत्कर्णमस्तकाः
बालं च तस्या उरसि क्रीडन्तम् अकुतो भयम् गोप्यस्तूर्णं समभ्येत्य जगुहुर्जात सम्भ्रमाः यशोदारोहिणीभ्यां ताः समं बालस्य सर्वतः रक्षामि दधिरे सम्यग् गोपुच्छभ्रमणादिभिः गोमूत्रेण स्नापयित्वा पुनर्गोरजसार्भकम् रक्षां चक्रुश्च शकृता द्वादशाङ्गेषु नामभिः गोप्यः संस्पृष्टसलिला अङ्गेषु करयोः पृथक् नेस्यात्मन्यथ बालस्य बीजन्यासमकुर्वता अव्यादजोङ्घ्रिमणिमांस्तवजान्वथोरु यज्ञोच्युतः कटितटं जठरं हयास्यः हृत्केशवस्त्वदुरईशयिनस्तु कण्ठं विष्णुर्भुजं मुखमुरुक्रमयीश्वरकम् चक्रग्रतः सह गदो हरिरस्तु पश्चात् त्वत्पार्श्वयोर्धनुरसी मधुहाजनश्च कोणेषु शङ्खौरुगायौपेन्द्रः तार्क्षक्षितौ हलधर पुरुषः समन्तात् इन्द्रियाणि हृषीकेशः प्राणान्नारायणोऽवतु श्वेतद्वीपपतिश्चित्तं मनो योगेश्वरोऽवतु वृष्णिगर्भस्तु ते बुद्धिम् आत्मानं भगवान् परः क्रीडन्तं पातु गोविन्दः शयानं पातु माधवः व्रजन्तमव्याद्वैकुण्ठा आसीनं त्वां श्रियःपतिः भुञ्जानं यज्ञभुक् पातु सर्वग्रहभयङ्करः डाकिन्यो यातु धान्यश्च कूष्माण्डायैर्भकग्रहाः भूतप्रेतपिशाचाश्च यक्षरक्षो विनायकाः कोटरा रेवती ज्येष्ठ पूतना मातृकादयः उन्मादाये हि अपस्मारा देह प्राणेन्द्रियद्रुहः स्वप्नदृष्टा महोत्पाता वृद्धबालग्रहाश्च ये सर्वे नश्यन्तु ते विष्णोर्नामग्रहणभीरवः श्रीशुक उवाच इति प्रणयबद्धाभिः गोपीभिः कृतरक्षणं पाययित्वा स्तनं माता सन्न्यवेशयदात्मजम् तावन्नन्दादयो गोपा मथुराया व्रजं गताः विलोक्य पूतना देहं बभूवुरतिविस्मिताः नूनं बतर्षिः सञ्जातो योगेशो वा समाससः स एव दृष्टो हि उत्पातो यदाहानकदुन्दुभिः कलेवरं परशुभिः चित्वा तत्ते व्रजौकसः दूरे क्षिप्त्वा अवयवशोऽन्यदहन् काष्ठधिष्ठितं दह्यमानस्य देहस्य धूमश्चागुरुसौरभः उत्थितकृष्णनिर्भुक्तः सपद्याहतपाप्मनः पूतनालोकबालघ्नी राक्षसीरुधिराशना जिघांसयापि हरये स्तनं दत्त्वापसद्गतिं किं पुनः श्रद्धया भक्त्या कृष्णाय परमात्मने यच्छन् प्रियतमं किं नो रक्तास्तन्मातरो यथा पद्भ्यां भक्तहृदिस्ताभ्यां वन्द्याभ्यां लोकवन्दितैः अङ्गं यस्या समाक्रम्य भगवानपि वत्स्तनं यातु धान्यपि सा स्वर्गम् अवाप जननी गतिं कृष्णभुक्तस्तनक्षीराः किमु गावोऽनुमातरः पयांसि यासामपि वत्पुत्रस्नेहस्नुतान्यलम् भगवान् देवकी पुत्रः कैवल्याद्यखिलप्रदः तासामविरतं कृष्णे कुर्वतीनां सुतेक्षणं न पुनः कल्पते राजन् संसारो ज्ञानसम्भवः कटधूमस्य सौरभ्यम् अवघ्राय वजौकसः किमिदं कुत एवेति वदन्तो व्रजमाययुः ते तत्र वर्णितं गोपैः पूतनागमनादिकं श्रुत्वा तन्निधनं स्वस्ति शिशोश्चासन् सुविस्मिताः नन्दस्वपुत्रमादाय प्रेत्यागतमुदारधीः मूर्ध्युपाघ्राय परमां मुदं लेभे कुरुद्वः य एतत्पूतना मोक्षं कृष्णस्यार्भकमद्भुतं शृणुया श्रद्धया मर्त्यो गोविन्दे लभते रतिम्। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवतमहापुराणम् अथ
सप्तमोऽध्यायः। राज उवाच येनावतारेण भगवान् हरिरीश्वरः करोति कर्णरम्याणि मनोज्ञानि च नः प्रभो। ये शृण्वतोपैत्यरतिर्वितृष्णा सत्त्वं च शुद्ध्यत्यचिरेण पुंसः। भक्तिर्हरौ तत्पुरुषे च सख्यं तदेव हारं वद मन्यसे चेत्। अथान्यदपि कृष्णस्य तोकाचरितमद्भुतं मानुषं लोकमासाद्य तज्जातिमनुरुन्धतः। श्रीशुक उवाच कदाचिदौत्थानिककौतुकाप्लवे जन्मर्क्षयोगे समवेतयोषितां वादित्रगीतद्विजमन्त्रवाचकैः चकार सूनोरभिषेचनं सति। नन्दस्य पत्नी कृतमज्जनादिकं विप्रैकृतस्वस्त्ययनं सुपूजितैः अन्नाद्यवासस्रगभीष्टधेनुभिः सञ्जातनिद्राक्षमशीशयच्छनैः। औत्थानिकौत्सुक्यमनामनस्विनी समागतान् पूजयति व्रजौकसः। नैवाशृणोद्वैरुदितं सुतस्य सा रुदन्स्तनार्थी चरणौ उदक्षिपत्। अधशयानस्य शिशोरनोल्पकप्रवाल मृद्वङ्घ्रिहतं न्यवर्तत। विध्वस्तनानारसकुप्यभाजनं व्यत्यस्तचक्राक्षविभिन्नकूबरं दृष्ट्वा यशोदा प्रमुखा व्रजस्त्रिय औत्थानिके कर्मणि याः समागताः। नन्दादयश्चाद्भुतदर्शनाकुलाः कथं स्वयं वै शकटं विपर्यगात्। ऊचुरव्यवसितमतीन् गोपान् गोपीश्च बालकाः रुदतानेन पादेन क्षिप्तमेतन्न संशयः। न ते श्रद्धधिरे गोपा बालभाषितमित्युता अप्रमेयं बलं तस्य बालकस्य न ते विदुः। रुदन्तं सुतमादाय यशोदाग्रहशङ्किता कृतस्वस्तेनं विप्रैः सूक्तैस्तनमपाययत्। पूर्ववत् स्थापितं गोपैः बलिभिः सपरिच्छदम् विप्राहुत्वार्चयाञ्चक्रुः दध्यक्षतकुशाम्बुभिः। ये असूयानृतदम्भेर्ष्या हिंसामानविवर्जिताः न तेषां सत्यशीलानाम् आशिषो विफलाकृताः। इति बालकमादाय सामर्ग्यजुरुपाकृतैः जलैः पवित्रौषधिभिः अभिषिच्य द्विजोत्तमैः वाचयित्वा स्वस्त्ययनं नन्दगोपः समाहितः। हुत्वा चाग्निं द्विजातिभ्यः प्रादादन्नं महागुणं गावः सर्वगुणोपेत वासस्रगृक्ममालिनीः। आत्मजाभ्युदयार्थाय प्रादात्ते चान्वयुञ्जता विप्रामन्त्रविदो युक्ताः तैर्याः प्रोक्तास्तथाशिषः। ता निष्फला भविष्यन्ति न कदाचिदपि स्फुटम्। एकदारोहमारूढं लालयन्ति सुतं सति गरिमाणं शिशोर्वोढुं न सेहे गिरिकूटवत्। भूमौ निधाय तं गोपी विस्मिता भारपीडिता महापुरुषमादध्यौ जगतामास कर्मसो। दैत्यो नाम्ना तृणावर्तः कंसभृत्यः प्रणोदितः चक्रवातस्वरूपेण जहारासीनमर्भकम्। गोकुलं सर्वमावृण्वन् दृष्टं चक्षुंशिरेणुभिः ईरयन् सुमहाघोरशब्देन प्रदिशो दिशः। मुहूर्तमभवद्गोष्ठं रजसा तमसावृतं सुतं यशोदा नापश्यत् तस्मिन्न्यस्तवती यतः। नापश्यत् कश्चनात्मानं परं चापि विमोहितः तृणावर्तनिसृष्टाभिः शर्कराभिरुपधृतः। इति खरपवनचक्रपां सुवर्ष्ये सुतपदवीमबला विलक्ष्य माता अतिकरुणम् अनुस्मरन्त्यशोचत्।
भुवि पतितामृतवत्सका यथा गौः रुदितमनुनिशम्य तत्र गोप्यो वृषमनुतप्तधियोश्रुपूर्णमुख्यः रुरुदुरनुपलभ्य नन्दसोनुम् पवनौ पारतापां सुवर्षवेगे तृणावर्तः शान्तरयो वात्यारूपधरो हरन् कृष्णम् नभोगतो गन्तुम् नाशक्नोद्भूरिभारभृत तमश्मानम् मन्यमान आत्मनो गुरुमत्तया गले गृहीत उत्स्रष्टुम् नाशक्नोदद्भुतार्भकम् गलग्रहणनिश्चेष्टो दैत्यो निर्गतलोचनः अव्यक्तरावो न्यपतत् सह बालो व्यसुर्व्रजे तमन्तरिक्षात् पतितम् शिलायाम् विशीर्ण सर्वावयवम् करालम् पुरम् यथा रुद्रशरेण विद्धम् श्रियो रुदत्यो ददृशुः समेताः प्रादाय मात्रे प्रतिहृत्य विस्मिताः कृष्णम् च तस्योरसि लम्बमानम् तम् स्वस्तिमन्तम् पुरुषादनीतम् विहाय सा मृत्युमुखात् प्रमुक्तम् गोप्यश्च गोपाः किल नन्दमुख्या लब्ध्वा पुनः प्रापुरतीव मोदम् अहो बतात्यद्भुतमेष रक्षसा बालो निवृत्तिम् गमितोऽभ्यगात् पुनः हिंस्रस्वपापेन विहिंसितः खलः साधुः समत्वेन भयाद्विमुच्यते किम् नस्तपश्चीर्णमधोक्षजार्चनम् पूर्तेष्टदत्तम् उत भूतसौहृदम् यत्सम्परेतः पुनरेव बालको दिष्ट्या स्वबन्धून् प्रणयन्नुपस्थितः दृष्ट्वाद्भुतानि बहुशो नन्दगोपो बृहद्वने वसुदेववचो भूयो मानयामास विस्मितः एकदार्भकमादाय स्वाङ्कमारोप्य भामिनी प्रस्नुतम् पाययामासास्तनम् स्नेहपरिप्लुता प्रीतप्रायस्य जननी सा तस्य रुचिरस्मितम् मुखम् लालयति राजन् जृम्भतो ददृशे इदम् खं रोदसी ज्योतिरनीकमाशाः सूर्येन्दुवह्निश्वसनाम्बुधींश्च द्वीपान्नगांस्तद्दुहितृर्वनानि भूतानि यानि स्थिरजङ्गमानि सा वीक्ष्य विश्वम् सहसा राजन् सञ्जातवेपतुः सम्मील्य मृगशावाक्षी नेत्रे आसीत् सुविस्मिता। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणम् अथ अष्टमोऽध्यायः। श्रीशुक उवाच गर्गः पुरोहितो राजन् यदूनां सुमहातपाः व्रजम् जगामनन्दस्य वसुदेव प्रचोदितः तं दृष्ट्वा परमप्रीतः प्रत्युत्थाय कृताञ्जलिः आनर्चाधोक्षजधिया प्रणिपातः पुरःसरम् सोपविष्टम् कृतातिथ्यम् गिरासूनृतया मुनिम् नन्दयित्वा ब्रवीद् ब्रह्मन् पूर्णस्य करवामकिम् महद्विचलनम् नॄणाम् गृहिणाम् दीनचेतसाम् निःश्रेयसाय भगवन् कल्पते नान्यथा क्वचित् ज्योतिषामयनम् साक्षात् यत्तज्ज्ञानमतीन्द्रियम् प्रणीतम् भवता येन पुमान् वेद परावरम् त्वम् हि ब्रह्मविदाम् श्रेष्ठः संस्कारान् कर्तुमर्हसि बालयोरनयो नॄणाम् जन्मना ब्राह्मणो गुरुः। गर्ग उवाच यदूनामहमाचार्यः ख्यातश्च भुवि सर्वतः सुतम् मया संस्कृतम् ते मन्यते देवकी सुतम् कंसः पापमतिः सख्यम् तव चानकदुन्दुभेः देवक्याष्टमो गर्भो न स्त्री भवितुमर्हति इति सञ्चिन्तयत् श्रुत्वा देवक्या दारिकावचः अपि हन्तागता शङ्कः तर्हि तन्नोनयो भवेत्। नन्द उवाच अलक्षितोऽस्मिन् रहसि मामकैरपि गोव्रजे कुरु द्विजाति संस्कारम् स्वस्ति वाचनपूर्वकम्। श्रीशुक उवाच
एवं सम्प्रार्थितो विप्रः स्वचिकीर्षितमेव तत् चकार नामकरणं गूढो रहसि बालयोः। गर्ग उवाच अयं हि रोहिणीपुत्रो रमयन् सुहृदो गुणैः आख्यास्यते राम इति बलाधिक्यात् बलं विदुः। यदो नाम पृथग्भावात् सङ्कर्षणमुशन्त्युत आसन् वर्णास्त्रयो ह्यस्य गृह्णतोऽनुयुगं तनोः। शुक्लो रक्तस्तथा पीत इदानीं कृष्णतां गतः प्रागयं वसुदेवस्य क्वचिज्जातस्तवात्मजः। वासुदेव इति श्रीमान् अभिज्ञासं प्रचक्षते बहूनि सन्ति नामानि रूपाणि च सुतस्य ते गुणकर्मानुरूपाणि तान्यहं वेद नो जनाः। एष वश्रेय आधास्यद् गोपगोकुलनन्दनः अनेन सर्वदुर्गाणि यूयमञ्जस्तरिष्यथा। पुराणेन व्रजपते साधवो दस्युपीडिताः अराजके रक्ष्यमाणा जिग्युर्दस्यून् समेधिताः। ये तस्मिन् महाभागाः प्रीतिं कुर्वन्ति मानवाः नारयोऽभिभवन्त्येतान् विष्णुपक्षानिवासुराः। तस्मान्नन्दात्मजोऽयं ते नारायणसमो गुणैः श्रिया कीर्त्यानुभावेन गोपायस्व समाहितः। इत्यात्मानं समादिश्य गर्गे च स्वगृहं गते नन्दप्रमुदितो मेने आत्मानं पूर्णमाशिषां। कालेन व्रजताल्पेन गोकुले रामकेशवौ जानुभ्यां सह पाणिभ्यां रिङ्गमाणौ विजहतुः। तावङ्घ्रियुग्ममनुकृष्य सरीसृपन्तौ घोषप्रघोषरुचिरं व्रजकर्दमेशो तन्नादहृष्टमनसावनुसृत्य लोकं मुग्धप्रभीतवदुपेयतुरन्ति मात्रोः। तन्मातरौ निजसुतौ घृणया स्तुवन्त्यौ पङ्काङ्गरागरुचिरौ उपगुह्य दोर्भ्यां दत्त्वा स्तनं प्रपिबतो स्म मुखं निरीक्ष्य मुग्धस्मिताल्पदशनं ययतुः प्रमोदम्। यर्ह्यङ्गनादर्शनीयकुमारलीलौ अन्तर्व्रजे तदबलाः प्रगृहीतपुच्छैः वत्सैरितस्ततौभौ अनुकृष्यमाणौ प्रेक्ष्यं तवुज्झितगृहा जहृषुर्हसन्त्यः। शृङ्ग्यग्निदंष्ट्रसि जलद्विजकण्टकेभ्यः क्रीडापरौ अतिचलौ स्वसुतौ निषेद्धुम् गृह्याणि कर्तुमपि यत्र न तज्जनन्यौ शेकातापतुरलं मनसो नवस्थाम्। कालेनाल्पेन राजर्षे रामकृष्णश्च गोकुले अघृष्टजानुभिः पद्भिः विचक्रमतुरञ्जसा। ततस्तु भगवान् कृष्णो वयस्यैर्व्रजबालकैः सह रामो व्रजस्त्रीणां चिक्रीडे जनयन्मुदम्। कृष्णस्य गोप्यो रुचिरं वीक्ष्य कौमारचापलं शृण्वत्याः किल तन्मातुः इति होचुः समागताः। वत्सान्मुञ्चन् क्वचिदसमये क्रोशसञ्जातः सः स्तेयं स्वाद्वत्यथ दधिपयः कल्पितैस्तेययोगैः। मर्कान् भोक्ष्यन् विभजति स चेन्नात्ति भाण्डं भिनत्ति द्रव्यालाभे स गृहकुपितो यात्युपक्रोश्यतोकान्। हस्ताग्राह्यो रचयति विधिं पीठकोलूखलाद्यैः छिद्रं ह्यन्तर्निहितवयुनः भाण्डेषु तद्वित्। ध्वान्तागारे धृतमणिगणं स्वाङ्गमर्थप्रदीपं काले गोप्यो यर्हि गृहकृत्येषु सुव्यग्रचित्ताः। एवं धार्ष्ट्यान्युशति कुरुते मेहनादीनि वास्तौ स्तेयोपायैर्विरचितकृतिः सुप्रतीको यथास्ते। इत्थं स्त्रीभिः सभयनयन श्रीमुखालोकिनीभिः व्याख्यातार्था प्रहसितमुखे
न ह्युपालब्धमैच्छत्। एकदा क्रीडमानास्ते रामाद्या गोपदारकाः कृष्णो मृदं भक्षितवानिति मात्रे निवेदयन् सा गृहीत्वा करे कृष्णमुपालभ्यैतैषिणी यशोदा भयसम्भ्रान्तप्रेक्षणाक्षमभाषत। कस्मात् मृदमदान्तात्मन् भवान् भक्षितवान् राः वदन्ति तावकाहेते कुमारास्तेऽग्रजोऽप्ययम्। श्रीकृष्ण उवाच नाहं भक्षितवानम्बा सर्वे मिथ्याभिशंसिनः यदि सत्यगिरस्तर्हि समक्षं पश्य मे मुखम्। श्रीशुक उवाच यद्येवं तर्हि व्यादेहि तुक्तः स भगवान् हरिः व्यादत्ताव्याहतैश्वर्यः क्रीडामनुजबालकः सा तत्र ददृशे विश्वं जगत्स्थास्नुचक्रं दिशः साद्रिद्वीपाब्धिभूगोलं सवायु अग्नीन्दुतारकं ज्योतिश्चक्रं जलं तेजो नभस्वान्यदेव च वैकारिकाणीन्द्रियाणि मनोमात्रा गुणास्त्रयः एतद्विचित्रं सहजीवकालस्वभावकर्माशयलिङ्गभेदं सूनोस्तनौ वीक्ष्य विदारितास्ये व्रजं सहात्मानम् अवापशङ्काम्। किं स्वप्न एतदुत देवमाया किं वा मदीयो बत बुद्धिमोहः अथोऽमुष्यैव ममार्भकस्य यः कश्चन उत्पत्तिकात्मयोगः अथो यथावन्न वितर्कगोचरं चेतो मनः कर्म वचोभिरञ्जसा यदाश्रयं येन यतः प्रतीयते सुदुर्विभाव्यं प्रणतास्मि तत्पदम्। अहं ममासौ पतिरेष मे सुतो व्रजेश्वरस्याखिलवित्तपासति गोप्यश्च गोपाः सह गोधनश्च मे यन्माययेत्थं कुमतिः स मे गतिः। इत्थं विदितत्वायां गोपिकायां स ईश्वरः वैष्णवीं व्यतनोन्मायां पुत्रस्नेहमयीं विभुः सद्यो नष्टस्मृतिर्गोपी सारोप्यरोहमात्मजम् प्रवृद्धस्नेहकलिलौ हृदयासीत् यथा पुरा त्रय्या चोपनिषद्भिश्च साङ्ख्ययोगैश्च सात्वतैः उपगीयमानमाहात्म्यं हरिं सामन्यतात्मजम्। राज उवाच नन्दः किम् अकरोत् ब्रह्मन् श्रेय एवं महोदयम् यशोदा च महाभागा पपौ यस्यास्तनं हरिः पितरौ नान्मविन्देतां कृष्णोदारार्भके हितं गायन्त्यद्यापि कवयो यत्लोकशमलापहम्। श्रीशुक उवाच द्रोणो वसूनां प्रवरो धरया सह भार्यया करिष्यमाण आदेशान् ब्रह्मणस्तमुवाचः जातर्योर्नो महादेवो भुवि विश्वेश्वरे हरौ भक्तिः स्यात् परमालोके ययाञ्जो दुर्गतिं तरेत् अस्त्वित्युक्तः स भगवान् व्रजे द्रोणो महायशाः जज्ञे नन्द इति ख्यातो यशोदासधराभवत् ततो भक्तिर्भगवती पुत्री भूते जनार्दने दम्पत्योर्नितरामासीत् गोपगोपीषु भारत कृष्णो ब्रह्मण आदेशं सत्यं कर्तुं व्रजे विभुः सह रामो वसंश्चक्रे तेषां प्रीतिं स्वलीलया। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणम् अथ नवमोऽध्यायः। श्रीशुक उवाच एकदा गृहदासीषु यशोदानन्दगेहिनी कर्मान्तरनियुक्तासु निर्ममन्थः स्वयं दधि यानि यानीह गीतानि तद्बालचरितानि च दधि निर्मन्थने काले स्मरन्ति तान्यगायत क्षौमं वासपृथुकटितटे बिभ्रति सूत्रनद्धं पुत्रस्नेहस्नुतकुचयुगं जातकम्पं च शुभ्रो रज्वाकर्षश्रमभुजचलत्कङ्कणौ कुण्डले च
स्विन्नं वक्त्रं कबरविगलत् मालती निर्ममन्था तां स्तन्यकामासाद्य मथ्नन्तीं जननीं हरिः गृहीत्वा दधिमन्थानं न्यषेधत्प्रीतिमावहन् तमङ्कमारूढमपाययत्स्तनं स्नेहस्नुतं सस्मितमीक्षति मुखम् अतृप्तमुत्सृज्य जवेन साययौ उत्सिच्यमाने पयसि द्वधिश्रिते सञ्जातकोपस्फुरितारुणाधरम् सन्दश्य दद्भिर्दधिमन्थभाजनम् भित्त्वा मृषाश्रुदृशदश्मनारहो जघासहय्यङ्गवमन्तरम् गतः उत्तार्य गोपी सुश्रुतम् पयः पुनः प्रविश्य सन्दृश्य च दध्यमत्रकम् भग्नम् विलोक्य स्वसुतस्य कर्म तत् जहासतम् चापि न तत्र पश्यति उलूखलाङ्घ्रेरुपरि व्यवस्थितम् मर्काय कामम् ददतम् शिचिस्थितम् हय्यङ्गवम् चौर्यविशङ्किते क्षणम् निरीक्ष्य पश्चात् सुतमागमच्छनैः तामात्तयष्टिम् प्रसमीक्ष्य सत्वरः ततो वरुह्यापससार भीतवत् गोप्यन्वधावन्नयमापयोगिनाम् क्षमम् प्रवेष्टुम् तपसेरितम् मनः अन्वञ्चमाना जननी बृहच्चलत् श्रोणीभराक्रान्तगतिः सुमध्यमा जवेन विस्रंसितकेशबन्धनच्युतप्रसूनानुगतिः परामृशत कृतागसम् तम् प्ररुदम् तमक्षिणी कर्ष्यन्तमञ्जन्मशिणी स्वपाणिना उद्वीक्षमाणम् भयविह्वलेक्षणम् हस्ते गृहीत्वाभिषयम् त्यवागुरत् त्यक्त्वा यष्टिम् सुतम् भीतम् विज्ञायार्भकवत्सला येष किल तम् बद्धुम् दाम्ना तद्वीर्यकोविदा न चान्तर्न बहिर्यस्य न पूर्वम् नापि चापरम् पूर्वापरम् बहिश्चान्तर्जगतो यो जगच्छयः तम् मत्वात्मजमव्यक्तम् मर्त्यलिङ्गमधोक्षजम् गोपीकोलूखले दाम्ना बबन्ध प्राकृतम् यथा तद्दामबध्यमानस्य स्वार्भकस्य कृतागसः द्व्यङ्गुलोनमभूत्तेन सन्दधेन्यच्च गोपिका यदासीत्तदपि न्यूनम् तेनान्यदपि सन्दधे तदपि द्व्यङ्गुलम् न्यूनम् यद्यदा दत्तबन्धनम् एवम् स्वगेहधामानि यशोदा सन्दधत्यपि गोपीनाम् सुस्मयन्तीनाम् स्मयन्ती विस्मिताभवत् स्वमातुः स्विन्नगात्राय विस्रस्तकबरस्रजः दृष्ट्वा परिश्रमम् कृष्णः कृपयासीत् स्वबन्धने एवम् सन्दर्शिता ह्यङ्गहरिणा भृत्यवश्यता स्ववशेनापि कृष्णेन यस्येदंसेश्वरम् वशे नेमम् विरिञ्चो न भवो न श्रीरप्यङ्गसंश्रया प्रसादम् लेभिरे गोपि यत्तत्प्राप विमुक्तिदात् नायम् सुखापो भगवान् देहिनाम् गोपिकासुतः ज्ञानिनाम् चात्मभूतानाम् यथा भक्तिमतामिह कृष्णस्तु गृहकृत्येषु व्यग्रायामातरि प्रभुः अद्राक्षीदर्जुनौ पूर्वम् गुह्यकौ धनदात्मजौ पुरा नारदशापेन वृक्षताम् प्रापितौ मदात् नलकोबरमणिग्रीवौ इति ख्यातौ श्रियान्वितौ। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणम् अथ 10मोऽध्यायः। राज उवाच कथ्यताम् भगवन्येतत्तयोः शापस्य कारणम् यत्तद्विगर्हितम् कर्म येन वा देवर्षेस्तमः। श्रीशुक उवाच रुद्रस्यानुचरौ भूत्वा सुदृप्तौ धनदात्मजौ कैलासोपवने रम्ये मन्दाकिन्याम् मदोत्कटौ वारुणीम् मदिराम् पीत्वा मदाघूर्णितलोचनौ श्रीजनैरनुगायद्भिः चेरतुः पुष्पिते वने अन्तःप्रविश्य गङ्गायाम् अम्भोजवनराजिनी
चिक्रीडतुर्युवतिभिः गजाविव करेणुभिः यदृच्छया च देवर्षिः भगवान् तत्र कौरवा अपश्यन्नारदो देवौ क्षीबाणौ समबुध्यता तं दृष्ट्वा व्रीडिता देव्यो विवस्त्राशापशङ्किताः वासांसि पर्यधुः विवस्त्रौ नैव गुह्यकौ तौ दृष्ट्वा मदिरामत्तौ श्रीमदान्धौ सुरात्मजौ तयोरनुग्रहार्थाय शापं दास्यन्निदं जगौ। नारद उवाच न ह्यन्योजुषतो जोष्यान् बुद्धिर्भ्रंशो रजो गुणः श्रीमदादाभिजात्यादिर्यत्र स्त्रीद्युतमासवः हन्यन्ते पशवो यत्र निर्दयैरजितात्मभिः मन्यमानैरिमं देहम् अजरा मृत्युनश्वरम् देवसंहितमप्यन्ते कृमिविड्भस्मसंहितम् भृतदृक्तत्कृते स्वार्थं किं वेदं निरयो यतः देहः किमन्नदातुः स्वं निषेक्तुर्मातुरेव च मातुः पितुर्वा बलिनः क्रेतुरग्ने शुनोऽपि वा एवं साधारणं देहम् अव्यक्तप्रभवाप्ययम् को विद्वानात्मसात् कृत्वा हन्ति जन्तोऽनृते सतः असतः श्रीमदान्धस्य दारिद्र्यं परमञ्जनम् आत्मौपम्येन भूतानि दरिद्रः परमीक्षते यथा कण्टकविद्वाङ्गो जन्तोर्नेच्छति तां यथा जीवसाम्यं गतो लिङ्गैर्न तथा विद्धकण्टकः दरिद्रो निरहं स्तम्भो मुक्तः सर्वमदैर्यः कृष्णं यदृच्छयाप्नोति तद्धि तस्य परं तपः नित्यं क्षुत्क्षामदेहस्य दरिद्रस्यान्नकाङ्क्षिणः इन्द्रियाण्यनुशुष्यन्ति हिंसापि विनिवर्तते दरिद्रस्यैव युज्यन्ते साधवः समदर्शिनः सद्भिक्षिणोति तं तर्ष्यं तताराद् विशुध्यति साधूनां समचित्तानां मुकुन्दचरणैषिणाम् उपेक्षैः किं धनस्तम्भैः असद्भिरसदाश्रयैः तदहं मत्तयोर्माध्व्या वारुण्या श्रीमदान्धयोः तमो मदं हरिष्यामि स्त्रैणयोरजितात्मनोः यदि मौलोकपालस्य पुत्रौ भूत्वा तमप्लुतौ न विवाससमात्मानं विजानीत सुदुर्मदौ अतोऽर्हतस्थावरतां स्यातां नैवं यथा पुनः स्मृतिः स्यात् मत्प्रसादेन तत्रापि मदनुग्रहात् वासुदेवस्य सान्निध्यं लब्ध्वा दिव्यशरच्छते वृत्ते स्वर्लोकतां भूयो लब्धभक्ति भविष्यतः। श्रीशुक उवाच एवमुक्त्वा स देवर्षिर्गतो नारायणाश्रमम् नलकूबरमणिग्रीवौ आसतुर्यमलार्जुनौ ऋषेर्भागवतमुख्यस्य सत्यं कर्तुं वचो हरिः जगामशनकैस्तत्र यत्रास्ताम्यमलार्जुनौ देवर्षिर्मे प्रियतमो यदिमो धनतात्मजौ तत्तथा साधयिष्यामि यद्गीतं तन्महात्मना इत्यन्तरेणार्जुनयोः कृष्णस्तु यमयोर्ययौ आत्मनिर्वेशमात्रेण तिर्यग्गतम् उलूखलम् बालेन निष्कर्षयतान्वगोलोखलं तत् दामोदरेण तरसोत्कलिताङ्घ्रिबन्धौ निष्पेततुः परमविक्रमितातिवेपस्कन्धप्रवालविटपौ कृतचण्डशब्दौ तत्र श्रिया परमया ककुभः स्फुरन्तौ सिद्धौ उपेत्य कुजयोरिव जातवेदाः कृष्णं प्रणम्य शिरसाखिललोकनाथं बद्धाञ्जलिविरजसौ इदमुचतुः स्म कृष्ण कृष्ण महायोगिन् त्वमाद्यः पुरुषः परः व्यक्ताव्यक्तमिदं विश्वं रूपं ते ब्राह्मणा विदुः त्वमेकः सर्वभूतानां देहा स्वात्मेन्द्रियेश्वरः त्वमेव कालो भगवान् विष्णुरव्यय ईश्वरः त्वं महान् प्रकृतिः सूक्ष्मा रजः सत्त्वतमोमयी त्वमेव पुरुषोऽध्यक्षः सर्वक्षेत्रविकारवित् गृह्यमाणैस्त्वमग्राह्यो विकारैः प्राकृतैर्गुणैः कोऽन्विहार्हति विज्ञातुं
प्राक्सिद्धम् गुणसंवृतः तस्मै तुभ्यम् भगवते वासुदेवाय वेधसे आत्मद्योतगुणैश्चन्न महिम्ने ब्रह्मणे नमः यस्यावतार ज्ञायन्ते शरीरेषु अशरीरिणः तैस्तैरतुल्यातिशयैः वीर्यैर्देहिष्वसङ्गतैः स भवान् सर्वलोकस्य भवाय विभवाय च अवतीर्णोऽंशभागेन साम्प्रतम् पतिराशिषाम् नमः परमकल्याण नमः परममङ्गल वासुदेवाय शान्ताय यदूनाम् पतये नमः अनुजानीहि नौ भूमन् तवानुचर किङ्करौ दर्शनम् नो भगवता ऋषेरासीदनुग्रहात् वाणी गुणानुकथने श्रवणौ कथायाम् हस्तौ च कर्मसु मनस्तव पादयोर्नः स्मृत्याम् शिरस्तव निवास जगत्प्रणामे दृष्टिः सताम् दर्शनेस्तु भवत्तनूनाम् श्रीशुक उवाच इत्थम् सङ्कीर्तितस्ताभ्याम् भगवान् गोकुलेश्वरः दाम्ना चोलूखले बद्धः प्रहसन्नाह गुह्यकौ श्रीभगवानुवाच ज्ञातम् मम पुरैवेतद् ऋषीणा करुणात्मना यः श्रीमदान्धयोर्वाग्भिः विभ्रंशोऽनुग्रहः कुतः साधूनाम् समचित्तानाम् सुतराम् मत्कृतात्मनाम् दर्शनान्नो भवेद्बन्धः पुंसोक्ष्णो सवितुर्यथा तद्गच्छतम् मत्परमो नलकूबरसादनम् सञ्जातो मयि भावो वाम् ईप्सितः परमो भवः श्रीशुक उवाच इत्युक्तौ तौ परिक्रम्य प्रणम्य च पुनः पुनः बद्धोलूखलमामन्त्र्य जग्मतोर्दिशमुत्तराम्।